Revision of eighth. So today we'll take the revision of eighth chapter. So I request Guruji to take the full line and then we'll follow him. So Shri Gurubhyo Namaha. Guruji, please start. Dr. Yes. Praveen, yeah, she has already now entered. Let's start. Kathyate Soma Devena Mug. वैद्य प्रबुद्धये कथ्यते सोम देवेन मुग्ध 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 वैद्य प्रबुद्धये परिभाषा रसेन्द्रस्य शास्त्रै सिद्धैश्च भाषिता परिभाषा रसेन्द्रस्य शास्त्रैः सिद्धैश्च भाषिता परिभाषा रसेन्द्रस्य शास्त्रैः सिद्धैश्च भाषिता अर्धम सिद्धरसस्य तैलघृतयोर्लेहस्य भागोष्ठमः अर्धम सिद्धरसस्य तैलघृतयोर्लेहस्य भागोष्टमः अर्धम सिद्धरसस्य तैलघृतयोर्लेहस्य भागोष्टमः संसिद्धाखिललोहचूर्णवटकादीनां तथा सप्तमः संसिद्धाखिललोहचूर्णवटकादीनां तथा सप्तमः संसिद्धाखिललोहचूर्णवटकादीनां तथा सप्तमः संसिद्धाखिललोहचूर्णवटकादीनां तथा सप्तमः संसिद्धखिललोहचूर्णवटकादीनां तथा सप्तमः यो दीयेतभिषग्वराय गतिभिर्निर्देशया धन्वन्तरिम् यो दीयेतभिषग्वराय गतिभिर्निर्दिश्य धन्वन्तरिम् यो दीयेतभिषग्वराय गतिभिर्निर्दिश्य धन्वन्तरिम् यो दीयेतभिषग्वराय गतिभिर्निर्दिश्य धन्वन्तरिम् यो दीयेतभिषग्वराय गतिभिर्निर्दिश्य धन्वन्तरिम् सर्वारोग्यसुखाप्तये निगदितो भागस्स धन्वन्तरे सर्वारोग्यसुखाप्तये निगदितो भागः स धन्वन्तरिः सर्वारोग्यसुखाप्तये निगदितो भागः स धन्वन्तरिः सर्वारोग्यसुखाप्ताये निगदितो भागः स धन्वन्तरिः सर्वारोग्यसुखाप्तये निगदितो भागः स धन्वन्तरेः भैषज्जक्रीणि तद्द्रव्यभागोऽप्येकादेशो हि यः भैषज्जक्रीणितद्रव्यभागो अप्येकादशो हि यः भैषज्जक्रीणितद्रव्यभागो अप्य एकादशो हि यः भैषज्जक्रीणितद्रव्यभागो अपि एकादशो हि यः भैषज्जक्रीणितद्रव्यभागो अपि एकादशो हि यः वणिगभ्यो गृह्यते वैद्यैः
रुद्रभागस्स उच्यते वणिग्भ्यो गृह्यते वैद्यैरुद्रभागः स उच्यते वणिग्भ्यो गृह्यते वैद्यैरुद्रभागः स उच्यते वणिभ्यो गृह्यते वैद्यैरुद्रभागः स उच्यते वणिग्भ्यो गृह्यते वैद्यैरुद्रभागः स उच्यते प्रगृह्याधिकरुद्रांशं यो समीचीनमौषधम् प्रगृह्याधिकरुद्रांशं यो समीचीनमौषधम् प्रगृह्याधिकरुद्रांशं यो समीचीनमौषधम् प्रगृह्याधिकरुद्रांशं यो असमीचीनमौषधम् प्रगृह्याधिकरुद्रांशं यो असमीचीनमौषधम् दापयेल्लुब्धधीर्वैद्यैः सस्याद्विश्वासघातकः दापयेल्लुब्धधीर्वैद्यः सस्याद्विश्वासघातकः दापयेल्लुब्धधीर्वैद्यः सस्याद्विश्वासघातकः दापयेल्लुब्धधीर्वैद्यः स स्याद्विश्वासघातकः दापयेल्लुब्धधीर्वैद्यः स स्याद्विश्वासघातकः धातुभिर्गन्धकाद्यैश्च निर्द्रवैर्मदितोरसः धातुभिर्गन्धकाद्यैश्च निर्द्रवैर्मर्दितोरसः धातुभिर्गन्धकाद्यैश्च निर्द्रवैर्मर्दितोरसः धातुभिर्गन्धकाद्यैश्च निर्द्रवैर्मर्दितोरसः धातुभिर्गन्धकाद्यैश्च निर्द्रवैर्मर्दितोरसः सुलक्षणकञ्जलाभो सौकज्जलीत्यभिधीयते सुष्लक्षणकज्जलाभौ असौ कज्जलित्यभिधीयते सुष्लक्षणः कज्जलाभौ असौ कज्जलित्यभिधीयते सुष्लक्षणः कज्जलाभो असौ कज्जलीत्यभिधीयते सुष्लक्षणः कज्जलाभो असौ कज्जलीत्यभिधीयते सद्रवा मर्दिता सैवा रसपङ्क इति स्मृतः सद्रवामर्दिता सैव रसपङ्क्ति स्मृतः सद्रवामर्दिता सैव रसपङ्क इति स्मृतः सद्रवामर्दिता सैव रसपङ्क इति स्मृतः अर्कांशुतुल्याद्रसतोतगन्धान् निष्कार्धतुल्याद् कुटितोऽभिकल्ये अर्कांशतुल्यादरसतो अथ गन्धनिष्कार्धतुल्यात् कुटितोऽभिकल्ये अर्कांशतुल्यादरसतो अथ गन्धनिष्कार्धतुल्यात् कुटितोऽभिकल्ये अर्कांशतुल्यादरसतो अथ गन्धान् निष्कार्धतुल्यात् कुटितोऽभिखल्ले अर्कांशतुल्यादरसतो अथ गन्धान् निष्कार्धतुल्यात् कुटितोऽभिखल्ले अर्कातपे तीव्रतरे विमर्द्या पिष्टी भवेत् सा नवनीतरूपा
अर्का तपे तीव्रतरे विमर्द्या पिष्टि भवेत् सा नवनीत रूपा अर्का तपे तीव्रतरे विमर्द्या पिष्टि भवेत् सा नवनीत रूपा अर्का तपे तीव्रतरे विमर्द्या पिष्टि भवेत् सा नवनीत रूपा अर्का तपे तीव्रतरे विमर्द्या पिष्टि भवेत् सा नवनीत रूपा खल्ले विमर्द्या गंधेन दुग्धेन सह पारदम् खल्ले विमर्द्य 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 गंधेन दुग्धेन सह पारदम् पेशना पिष्टतां याति सापि सापि ष्ठीतिमता परैः पेशणात् पिष्टतां याति सापि ष्ठीतिमता परैः पेशणात् पिष्टतां याति सापि ष्ठीतिमता परैः पेषणात् पिष्टतां याति सा पिष्टीति मता परैः पेषणात् पिष्टतां याति सा पिष्टीति मता परैः चतुर्थां शसुवर्णेन रसेन कृतिपि कृतपि पिष्टिका चतुर्थांश सुवर्णेन रसेन कृतपिष्टिका चतुर्थांश सुवर्णेन रसेन कृतपिष्टिका चतुर्थांश सुवर्णेन रसेन कृतपिष्टिका चतुर्थांश सुवर्णेन रसेन कृतपिष्टिका भवेत् पातन पिष्टी सा रसस्योत्तम सिद्धिदा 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 भवेत् पातन पिष्टी सा रसस्योत्तम तम सिद्धिदा रूप्यं वा जातरूपं वा रसगंधाधिभिर्हतम् रूप्यं वा जातरूपं वा रसगंधाधिभिर्हतम् रूप्यं वा जातरूपं वा रसगंधाधिभिर्हतम् रूप्यं वा जातरूपं वा रसगंधादिभिर्हतम् रूप्यं वा जातरूपं वा रसगंधादिभिर्हतम् समुत्थितं च बहुशः साकृष्टिः मतारयोः समुत्थितं च बहुशः सा कृष्टिः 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 मतारयोः कृष्टिं क्षिपेत् सुवर्णार्तन् सुवर्णार्तन् नवर्णे ईयते तया कृष्टिं क्षिपेत् सुवर्णन्तर्नवर्णो हीयते तया कृष्टिं क्षिपेत् सुवर्णन्तर्नवर्णो हीयते तया दृष्टिं क्षिपेत सुवर्णान्तर्नवर्णो हीयते तया
कृष्टिं क्षिपेत् सुवर्णान्तर्न वर्णो हीयते तया। स्वर्णकृष्ट्या कृतं बीजं रसस्य परिरञ्जनम्। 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 ताम्रं तीक्ष्णसमायुक्तं द्रुतं निक्षिप्य भूरिशः। ताम्रं तीक्ष्णसमायुक्तं द्रुतं निक्षिप्य भूरिशः। ताम्रं तीक्ष्णसमायुक्तं द्रुतं निक्षिप्य भूरिशः। सगन्धलकुचद्रावे निर्गतं वरलोहकम्। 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 तेन रक्तीकृतं स्वर्णं हेम रक्तीत्युदाहृतम्। तेन रक्तीकृतं स्वर्णं हेम रक्तिमित्युदाहृतम्। तेन रक्तीकृतं स्वर्णं हेम रक्तीत्युदाहृतम्। तेन रक्तीकृतं स्वर्णं हेम रक्ति उदाहृतम्। तेन रक्तीकृतं स्वर्णं हेम रक्ति उदाहृतम्। निक्षिप्ता साद्रुते स्वर्णे स्वर्णोत्कर्षविधायिनी। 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 तारस्य रञ्जने चापि बीजरागविधायिनी। तारस्य रञ्जने चापि बीजरागविधायिनी। तारस्य रञ्जने चापि बीजरागविधायिनी। तारस्य रञ्जनी चापि बीजरागविधायिनी। तारस्य रञ्जनी चापि बीजरागविधायिनी। एवमेव प्रकर्तव्या ताररक्ती मनोहरा। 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 रञ्जनी खलु रूप्यस्या बीजा नामपि रञ्जनी। रञ्जनी खलु रूप्यस्य बीजानामपि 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 रञ्जनी। मृते वृते न वा बद्धरसे न वान्यालोहे न वा साधितमन्यलोहम्। मृतेन्वा बद्धरसेन्वा अन्यलोहेन्वा साधितमन्यलोहम्।
मृतेन्वा बद्धरसेन्वा अन्यलोहेन्वा साधितम् अन्यलोहम्। मृतेन्वा बद्धरसेन्वा अन्यलोहेन्वा साधितम् अन्यलोहम्। मृतेन्वा बद्धरसेन्वा अन्यलोहेन्वा साधितम् अन्यलोहम्। शीतं च पीतत्वमुपागतं त ईलं हि चन्द्रानदयोः प्रसिद्धम्। शीतं च पीतत्वमुपागतं ततद्दलं हि चन्द्र अनलयोः प्रसिद्धम्। शीतं च पीतत्वमुपागतं तद्दलं हि चन्द्रनलयोः प्रसिद्धम्। सितं च पीतत्वमुपागतं तद्दलं हि चन्द्रानलयोः प्रसिद्धम्। सितं च पीतत्वमुपागतं तद्दलं हि चन्द्रानलयोः प्रसिद्धम्। आभासकृतबद्धेन रसेन सहयोजितम्। आभासकृतबद्धेन रसेन सहयोजितम्। आभासकृतबद्धेन रसेन सहयोजितम्। आभासकृतबद्धेन सहयोजितम्। आभासकृतबद्धेन रसेन सहयोजितम्। साधितं वान्यलोहेन शीतं पीतं च तद्दलम्। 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 साधितं वान्यलोहेन स्थितं पीतं च तद्दलम्। माक्षिक्षेण हतं ताम्रं दशपारं समुत्थितम्। माक्षिकेण हतं ताम्रं दशवारं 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 समुत्थितम्। तद्वद्विशुद्धनादं हि द्वितीयं तच् दुष्फलम्। तद्वद्विशुद्धनागं हि द्वितीयं तच्च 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 दुष्फलम्। नीलाञ्जनहतं भूय सप्तवारं समुत्थितम्। नीलाञ्जनहतं भूयः सप्तवारं समुत्थितम्। नीलाञ्जनहतं भूयः सप्तवारं समुत्थितम्। नीलाञ्जनहतं भूयः सप्तवारं समुत्थितम्। नीलाञ्जनहतं भूयः सप्तवारं समुत्थितम्। इति संसिद्धमेतद्धि शुल्बनागं प्रकीर्यते। इति संसिद्धमेतद्धि शुल्बनागं प्रकीर्त्यते। इति संसिद्धमेतद्धि शुल्बनागं प्रकीर्त्यते।
इति संसिद्धमेतद्धि शुल्वनागं प्रकीर्यते इति संसिद्धमेतद्धि शुल्वनागं प्रकीर्यते. So with this we stop here and we'll take the remaining part tomorrow. And thank you all for joining and making it a success. Thank you all. Have a blessed day ahead. Namaste to all. Namaste.